प्रधानमंत्री नरेंद्र मोदी अद्य दृश्यश्रव्यतन्त्रप्रणालिकया महाराष्ट्रे 11,500 संख्याकानां प्रमोद महाजन ग्रामीण विकास कौशल विकास केन्द्राणां शुभारम्भं कुर्यात्। ग्रामीण युवजनेभ्यः आजीविकावसराः भवेयुः संवर्धिताः एतेन। बिहार यात्रायाः द्वितीये दिने राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य मोतिहारी स्थले महात्मा गांधी केन्द्रीय विश्वविद्यालयस्य प्रथमे दीक्षान्तसमारोहे उपस्थिता स्यात्। ततः पटनानगरं सम्प्राप्य सायंकाले अखिल भारतीय आयुर्विज्ञान संस्थानस्य एम्स इत्येतस्य प्रथमे दीक्षान्तसमारोहे उपस्थीयात्। निर्वाचनाय सम्बद्धेषु राज्येषु प्रचारकार्यं द्रुततरम्। केन्द्रीय गृहमंत्री अमित शाह जगदलपुर कोंडागांव इत्यत्र कुर्यात् जनसभाम्। अपरत्र तेलंगाना राज्ये कांग्रेस नेता राहुल गांधी इत्यसौ अपि प्रचारकार्ये मग्नः। तेलंगाना निर्वाचनपरां रणनीतिमाश्रित्य भाजपा इत्येतस्य दलस्य विशिष्टं मेलनम्। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य प्रभृति दिनद्वयाय सिंगापुर यात्रायै प्रवृत्तः। यात्रायाः क्रमे असौ सिंगापुरस्य विदेशमन्त्रिणम् अथ तत्रत्यं शीर्षनेतृत्वमपि सम्मिल्य भारतपरस्य क्षेत्रीयसम्मेलनस्य अध्यक्षतां कुर्यात्। इस्राएल हमास इत्येतयोः मध्ये भीषणसंघर्षः प्रवर्तमानः एव। संयुक्तराष्ट्रे इस्राएलदेशस्य दूतेन वर्तमानम् आक्रमणम् आधुनिकविश्वेतिहासे सर्वतः बृहद् निरूपितम्। तत्र इस्राएलदेशे तावत् बाइडेन् इत्येतस्मात् पश्चात् ऋषि सुनकः अद्य आगच्छेत्। प्रधानमन्त्रिणा नेतन्याहु इत्येतेन सह मेलनम्। अथ क्रीडावार्तासु अन्ताराष्ट्रिय क्रिकेट परिषदः विश्वचषक प्रतियोगितायाम् अद्य भारत बांग्लादेशयोः मध्ये क्रीडिता स्यात् महत्वपूर्ण स्पर्धा। प्रतियोगितायाम् एतस्यां विजयरथे अस्ति समारूढं भारतम्। अभिवादे अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य दृश्यश्रव्यतन्त्रप्रणालिकया महाराष्ट्रे 11,500 प्रमोद महाजन ग्रामीण कौशल विकास केन्द्राणां शुभारम्भं कुर्यात्। एतानि केन्द्राणि महाराष्ट्रस्य 34 ग्रामीणजनपदेषु स्थाप्यमानानि सन्ति। एतानि ग्रामीण कौशल विकास केन्द्राणि ग्रामीण युवभ्यः वृत्त्यवसरप्रदानाय विभिन्नेषु क्षेत्रेषु कौशल विकास प्रशिक्षण कार्यक्रमस्य आयोजनं कुर्युः। एतदनु प्रत्येकमपि केन्द्रं न्यूनातिन्यूनं व्यावसायिके पाठ्यक्रमद्वये प्रायः 100 युवजनान् प्रशिक्षयिष्यति। एतत् प्रशिक्षणं राष्ट्रीय कौशल विकास परिषदः अन्तर्गतं सूचीबद्धोद्योगजगतः सहभागिभिः अभिकरणैः च प्रदीयमानमस्ति। एतेषां केन्द्राणां स्थापनया कुशल जनशक्ति विकास दिशि महत्वपूर्णा प्रगतिः प्राप्स्यते। बिहार यात्रायाः द्वितीये दिने राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य मोतिहारी स्थले महात्मा गांधी केन्द्रीय विश्वविद्यालयस्य प्रथमे दीक्षान्तसमारोहे सम्मिल्य विश्वविद्यालयस्य मेधावी छात्रेभ्यः प्रमाणपत्राणि पदकानि च प्रयच्छेत्। अनन्तरं राष्ट्रपतिः पटनानगरं सम्प्राप्य सायंकाले अखिल भारतीय आयुर्विज्ञान संस्थानस्य एम्स इत्येतस्य प्रथमे दीक्षान्तसमारोहे उपस्थीयात्। दीक्षान्तसमारोहे सहभागानन्तरं राष्ट्रपतिः पटना राजभवने विशेषतया वञ्चितवर्गस्य जनजातीयसमूहस्य सदस्यैः समं संवादं समाचरेत्। निजयात्रायाः अन्तिमे दिने अर्थात् श्वः राष्ट्रपतिः गयानगरं सम्प्राप्य दक्षिणबिहारे स्थितस्य केन्द्रीय विश्वविद्यालयस्य तृतीये दीक्षान्तसमारोहे अपि सम्मिलिता स्यात्। सहैव राष्ट्रपतिः बोधगया स्थिते महाबोधिमन्दिरे पूजामपि अनुष्ठीयात्। इतः पूर्वं गतदिने राष्ट्रपतिः बापू सभागारे बिहारस्य चतुर्थकृषिक्षेत्रगतस्य प्रारूपस्य शुभारम्भं कृतवती। अत्र अवसरे राष्ट्रपतिपदासीना द्रौपदी मुर्मुः उक्तवती यत् कृषिः बिहारस्य लोकसंस्कृतेः महत्वपूर्णभागत्वेन अथ बिहारस्य अर्थव्यवस्थायाः मूलाधारत्वेन अस्ति। राष्ट्रपतिवर्या कथितवती यत् बिहारस्य शस्यभूतया लवेटिकया इथेनॉल इत्याख्यस्य इन्धनस्य उत्पादनं जायमानमस्ति। राष्ट्रपतिना ततः उक्तं यत् एतेन तावत् देशे जीवाश्मेन्धने आधुनिकोर्जासुरक्षायां च निर्भरता अल्पमिता भवेत्। तदर्थम् अथ पर्यावरणस्य संरक्षणदिशि एषः एकः महत्वपूर्णः पदक्रमः इति।
राष्ट्रपतिपदासीना द्रौपदी मुर्मुः त्रिपुरा ओडिशा इति राज्यद्वयाय नवराज्यपालयोः नियुक्तिं कृतवती। इन्द्रसेन रेड्डी नल्लू इत्यसौ त्रिपुरायाः राज्यपालपदभारं ग्रहीष्यति। सः सत्यदेव नारायणार्यस्य स्थानं ग्रहीष्यति। झारखण्डस्य पूर्वमुख्यमन्त्री रघुवरदासः ओडिसाराज्यस्य नवराज्यपालः नियुक्तः जातः। तावत् रघुवरदासस्य नियुक्तिः निवर्तमानराज्यपालस्य प्रोफेसर गणेशी लाल इत्यस्य स्थाने सञ्जाता अस्ति। पञ्चसु राज्येषु आयोजयिष्यमाणानि विधानसभानिर्वाचनानि आलक्ष्य सर्वाणि अपि दलानि शक्तिम् अनतिक्रम्य प्रचारकार्याणि समाचरन्ति। केन्द्रीयगृहमन्त्री भाजपा इति दलस्य वरिष्ठः नेता च अमितशाहः अद्य छत्तीसगढ़स्य जगदलपुरे कोण्डाग्रामे च नैर्वाचनिकजनसभाः सम्बोधयेत्। 90-सदस्यात्मिकायै विधानसभायै निर्वाचनकार्यक्रमस्य घोषणायाः अनन्तरम् अमितशाहस्य एषा द्वितीया छत्तीसगढ़यात्रा स्यात्। अपरत्र तेलंगाना विधानसभा निर्वाचनानि आलक्ष्य कांग्रेसदलस्य नेता राहुल गान्धी अद्य अपि प्रचारकार्यं कुर्यात्। राहुल गान्धी अद्य अनेकाः जनसभाः सम्बोधयेत्। सममेव सः विजयभेरी इत्याख्यां यात्राम् अपि समाचरेत्। एतदतिरिच्य तेलंगानाराज्यस्य निर्वाचनपरकरणनीतिमधिकृत्य भाजपेति दलस्य समितेः विशिष्टं सम्मेलनमपि आयोजितं भवेत्। अधुना अल्पविरामस्य कालः। अल्पविरामानन्तरं झटिति सम्मिलामः। मैं क्या जी, सब जानते हैं, जहां दिखे मारियो, अपना समझ के खा लियो। अब क्या देख रहे हो पापा? तुम कहते हो ना कि स्टॉक मार्केट में बहुत सोच समझकर इन्वेस्ट करना चाहिए, बस थोड़ा सा ज्ञान ले रहा हूं। किससे? अरे एक स्टॉक्स एक्सपर्ट है, मस्त एजुकेशनल वीडियोस बनाता है और अच्छी इन्वेस्टमेंट की टिप्स भी देता है। पापा इन वीडियोस पे ना जाएं। अपना रिसर्च खुद करें या सेबी रजिस्टर्ड इन्वेस्टमेंट एडवाइजर से संपर्क करें। एजुकेशन के नाम पर कुछ इन्फ्लुएंसर्स अक्सर इन्वेस्टर को मिसगाइड करते हैं, नुकसान आपका होगा। सोच कर समझ कर इन्वेस्ट कर। पुनरपि स्वागतं वार्ताप्रसारणे समेषाम्। वियतनामदेशस्य सफलां यात्रां सम्पाद्य विदेशमन्त्री डॉक्टर एस जयशङ्करः अद्य प्रभृति दिनद्वयाय सिङ्गापुरयात्रायै प्रवृत्तः स्यात्। तावत् एतस्याः यात्रायाः क्रमे भारतीयविदेशमन्त्री सिङ्गापुरस्य विदेशमन्त्रिणम् अथ तत्रत्यस्य शीर्षनेतृत्वदलमपि सम्मिलेत्। सः भारतपरस्य क्षेत्रीयसम्मेलनस्य अपि अध्यक्षतां कर्तुं तत्परः भवेत्। ध्यातव्यम् एतत् यत् भारत-सिङ्गापुरगतः सम्बन्धः 15-अधिक-द्विसहस्रतमाब्दे रणनीतिसहयोगं यावत् संवर्धितं गतः आसीत्। अथ ततः प्रभृति एव देशद्वयमध्ये द्विपक्षस्तरीये सहयोगक्षेत्रे भूयसी वृद्धिः अंकिता दरीदृश्यते। गतदिने प्रधानमन्त्रिणः नरेन्द्रमोदिनः अध्यक्षतायां मन्त्रिमण्डलीयम् उपवेशनं समाचरितं गतम्। केन्द्रप्रशासनस्य कर्मचारिभ्यः महार्घता देयमानं सेवानिवृत्तिवेतनं च ऐषमः जुलै मासतः 4% यावत् वर्धिष्यते इति निर्णयः गृहीतः जातः। एतेन सममेव केन्द्रीयकर्मचारिणां वेतनमपि समेधितं। मन्त्रिमण्डले कृतेषु निर्णयेषु तस्मिन् विषये केन्द्रीयमन्त्री अनुरागसिंह ठाकुरः सर्वं सूचितवान्। केंद्र सरकारी के कर्मचारियों का देय डियरनेस अलाउंस और पेंशनर्स का देय डियरनेस रिलीफ में 1 जुलाई 2023 से 4% की वृद्धि करने का निर्णय किया गया है। इससे कुल मिलाकर देश भर में करोड़ों सरकारी कर्मचारी जो केंद्र सरकार के और पेंशनर्स उनको लाभ मिलेगा। ये वृद्धि अब कुल मिलाकर देखा जाए तो 42% से बढ़ाकर 46% हो जाएगी, जब 4% बढ़ोतरी हुई। इस्राएल हमास इत्येतयोः युद्धमध्ये गाजाक्षेत्रं यावत् ब्राजीलदेशस्य प्रस्तावे संयुक्तराष्ट्रे मतदानं जातं। तत्र पक्षे 12 मतदानानि आप्तानि, विरोधे एकमेव मतं प्राप्तं गतम्। ध्यातव्यमस्ति यत् हमास इत्यातङ्किभिः कृतेन इस्राएलदेशे आक्रमणेन 1400 जनाः मारितं गताः सन्ति। महिलानां विरुद्धमपि तत्र दुष्कृत्यादीनि जातानि।
अन्ताराष्ट्रीय क्रिकेट परिषदः विश्वचषक प्रतियोगितायाम् अद्य भारत-बांग्लादेशयोः मध्ये महत्त्वपूर्णस्पर्धा क्रीडिता स्यात्। भारतीयं दलं साम्प्रतं यावत् विश्वचषक प्रतियोगितायाम् एतस्याम् अनारतं विजयरथे अस्ति समारूढम्। अद्यतनीं स्वकीयां चतुर्थीं स्पर्धां विजेतुं तावत् रोहित शर्मणः नेतृत्वे भारतीयं दलं कृतप्रयत्नं स्यात्। ध्यातव्यमस्ति यत् अन्ताराष्ट्रीय क्रिकेट परिषदः विश्वचषक प्रतियोगितायाम् एतयोः दलयोः मध्ये चतस्रः स्पर्धाः क्रीडिताः जाताः, यत्र स्पर्धात्रयं भारतीयं दलम् अथ एकां स्पर्धां बांग्लादेशीयं दलमपि विजितवत् अस्ति। एवम् अद्यतनीं स्पर्धां विजेतुं दलद्वयमध्ये पुनरपि संघर्षः द्रष्टुं शक्येत। एकदिवसीयायाः विश्वचषक प्रतियोगितायाः अन्तर्गतं गतदिने क्रीडिते षोडशे द्वन्द्वे न्यूजीलैण्ड् दलेन अफगानिस्तानं 49 धावनाङ्कैः पराभूय विजयः प्राप्तः। प्रवर्तमानायां विश्वचषक प्रतियोगितायां न्यूजीलैण्ड् दलस्य एषः चतुर्थः विजयः अस्ति। एतेन विजयेन सममेव न्यूजीलैण्ड् दलम् अङ्कतालिकायां शीर्षक्रमं प्राप्तवत्। अद्य नवरात्रपर्वणः पञ्चमं दिनम् अस्ति। सम्पूर्णे अपि देशे मातुः दुर्गायाः नवदिनात्मकः उत्सवः आस्थया उल्लासेन च आचर्यते। मुम्बै महानगरस्य मुम्बादेवी मन्दिरे अद्य प्रातःकाले एव नीराजनम् अनुष्ठितं गतम्। अद्य देव्याः मातुः पञ्चमस्वरूपस्य स्कन्दमाता इत्याख्यस्य आराधना विधीयते। मन्दिरेषु मातुः नाम्नः जयघोषः गुञ्जायमानः अस्ति। गृहेषु अपि मातुः एतत् रूपं विशेषतया पूज्यमानमस्ति। मान्यतानुसारं स्कन्दमाता इत्येतस्याः रूपं युद्धदेवतायाः मातुः नाम्ना अपि ज्ञायते। अथ एतस्य मातृरूपस्य आराधनाविधिना भक्ताः कष्टमुक्तिं प्राप्नुवन्ति। तत्रैव दिल्ल्यामपि नवरात्रस्य पञ्चमे दिने अद्य प्रातः झण्डेवालान् मन्दिरे आराधिक्यम् अनुष्ठीयमानम् अस्ति। नवरात्रपर्वणि एकतः तु मन्दिरेषु गृहेषु मातृदुर्गायाः आराधना विधीयमाना अस्ति। तत्रैव गरबा क्रीडामाध्यमेन अपि दुर्गामातरं प्रति आस्था अभिव्यज्यमाना अस्ति। तावत् राजकोटस्थले महिलाः शीर्षे अग्निगोलकं स्थापयित्वा गरबा इति खेलविशेषं खेलितवत्यः। तत्रैव सूरतनगरे अपि गरबाक्रीडायाः उत्साहः दृष्टिं गतः। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।